नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यन्नत्वा कृतकृत्या स्युः तन्नमामि गजाननम् अधिसभं विराजमानान् रामकृष्ण मठस्य सहसंघाध्यक्षान् स्वामी भजनानंदजी महाराजपादान् अस्मद्विश्वविद्यालयस्य प्रतिकुलाधिपतीन् स्वामी आत्मप्रियानंदजी महाराजपादान् संस्कृतदर्शनविभागस्य विभागाध्यक्षान् डॉक्टर राकेशदास महाभागान् अन्यांश्च महाराजाचार्यादीन् नमस्कृत्य अहम् अक्षसूक्तम् इति वैदिकसूक्तं परिचाययितुं प्रयते। वेदः कः इति प्रश्ने बहुब्रीक् प्रतिशाख्ये प्रोक्तं विद्यन्ते धर्मादयः पुरुषार्थाः यैः ते वेदाः। एतस्य अर्थः भवति धर्मः, अर्थः, कामः, मोक्षः इत्येते चत्वारः पुरुषार्थाः येन प्राप्यते सः एव वेदः। एवञ्च तत्र चत्वारो वेदाः सन्ति इति वयं जानीमः। ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः इति। इदम् अक्षसूक्तम् एतेषु वेदेषु ऋग्वेदान्तर्गतम्। ऋग्वेदस्य दशममण्डलस्य 34तमम् इदं सूक्तम्। दशममण्डलस्य तृतीये अनुवाके इदं सूक्तं वर्तते। अस्मिंश्च सूक्ते चतुर्दश ऋचः सन्ति। इदानीम् अक्षसूक्तम् इति पदस्य कः अर्थः इति पश्यामः। अक्ष इति पदस्य नाम अक्षसूक्तम् इति पदे विराजमानस्य अक्षपदस्य अर्थः पाशकः, द्यूतः इति वा। बङ्गभाषायाम् एतस्य पदस्य अर्थः जुआ इति। ततः परं सूक्तम् इति पदं सुष्ठु उक्तं सूक्तं शोभनोक्ति विशिष्टम् इत्यर्थः। सुपूर्वकात् वच् धातोः क्तप्रत्यये सूक्तम् इति पदं निष्पद्यते। इदानीं सूक्तस्य अस्य कः ऋषिः इति पश्यामः। सूक्तस्य अस्य मन्त्रद्रष्टा ऋषिः भवति इलूषस्य पुत्रः कवशः। मुजवतः पुत्रः अक्षः वा। इलूषपुत्रत्वात् कवशः ऐलूषः इति पदेनापि अभिधीयते। कवशार्षेः ज्ञानं वयम् ऐतरेयब्राह्मणात् कौशितकीब्राह्मणाच्च प्राप्तुं शक्नुमः। तत्र उक्तम् अयं कवशार्षिः एकः अब्राह्मणः आसीत्। तस्मात् अन्ये आचार्याः नाम ऋषयः तं वेदज्ञानात् निराकृतवन्तः। तदा परन्तु सरस्वती कृपावशात् सः वैदिकज्ञानम् अलभत। इदानीं छन्दः। अक्षसूक्तस्य कः छन्दः। अस्मिन् सूक्ते त्रिष्टुप् छन्दो विराजते। सप्तममन्त्रे च जगतीच्छन्दः वर्तते। पिङ्गलाचार्येण विरचिते छन्दसूत्रे एकं परिभाषासूत्रं वर्तते त्रिष्टुभो रुद्राः इति। अत्र रुद्रपदेन एकादशाक्षराणि बोध्यन्ते। तेन त्रिष्टुप् छन्दसि एकादशाक्षराणि प्रतिपादम् एकादशाक्षराणि भवन्ति इति ज्ञायते। जगतीच्छन्दसि नाम जगतीच्छन्दो विषये पिङ्गलाचार्येण सूत्रितं यत् जगत्याः आदित्याः इति। अत्र आदित्यपदेन 12 अक्षराणि बोध्यन्ते। तेन जगतीच्छन्दसि प्रतिपादं 12 अक्षराणि भवेयुः। इदानीं देवता। सूक्तस्य अस्य देवता भवति अक्षः। 13 मन्त्रस्य तु देवता अस्ति कृषिः। एवञ्च अत्र द्रष्टुं शक्यते अस्मिन् सूक्ते अचेतनवस्तु देवतारूपेण स्वीकृतं। न केवलम् अस्मिन् सूक्ते ऋग्वेदस्य बहुषु सूक्तेषु अचेतनवस्तुषु मनुष्येतरप्राणिषु च देवतात्वं स्वीकृतं। यथा श्रद्धा, नदी, अश्वः, मण्डूकः इत्यादिषु। एवं
अत्र तु मूललक्ष्यं ब्रह्मोपासनम् एव। नाम स्वरूपचिन्तया ब्रह्मोपासनस्य काठिन्यात् अचेतनवस्तुषु ब्रह्मोपासनाय अचेतनवस्तूनि स्वीकृतानि। इदानीम् अहं अ, प्रतिमन्त्रम् अस्य सूक्तस्य प्रतिमन्त्रं संक्षेपेण सामान्यार्थं प्रदर्शयामि। तत्र प्रथमो मन्त्रः भवति प्रावेपा मा बृहतो मादयन्ति प्रभातेजा इरिणे बर्वृतानाः सोमस्येव मौजवतस्य भक्षो विभीदको जागृविर्मह्यमच्छान्। अस्य अर्थः उर्वरप्रदेशे जाताः महतः विभीतकस्य काष्ठात् निर्मिताः आस्फारे कंपनशीलाः अक्षाः माम हर्षयन्ति। आस्फारः नाम তিপান্নটা ঘর বিশিষ্ট একটা ছক, যেখানে এই অক্ষ মানে জুয়াটা খেলা হয়, সেটাকে আসফার বলা হয়। अत्र आस्फारे कंपनशीलाः अक्षाः माम हर्षयन्ति। यथा मुजवती पर्वते जातस्य सोमस्य पानं हर्षयति तद्वत् अक्षः माम हर्षयति। द्वितीयः मन्त्रः नमामिमेथ न जिहिड एषा शिवा सखिभ्य उत मह्यमासीत् अक्षस्याहमेकपरस्य हेतोर् अनुव्रतामपजाया मरोधम्। अस्य अर्थः भवति मदीया जाया मां प्रति क्रोधं न प्रदर्शितवती न च लज्जितवती अस्मन् मित्रेभ्यः मह्यं च सुखकरी आसीत्। एतादृशीम् अनुकूलां जायाम् अक्षस्य कारणात् अहं परित्यक्तवान् अस्मि। तृतीयः मन्त्रः द्वेष्टि श्वश्रुरपजाया रुणद्धि ननाथितो विन्दते मर्डितारम् अश्वस्येव जरतो वस्न्यस्य नाहं विन्दामि कितवस्य भोगम्। अस्य अर्थः भवति श्वश्रुः अर्थात जायायाः माता मां निन्दति, जाया च गृहं प्रति आगमनात् मां वारयति। धनं याचमानः अपि द्यूतक्रीडासक्तः जनः कमपि सुखदातारं जनं न लभते। यथा वृद्धः अश्वः अनादृतः भवति तथा अश्वस्य इव अहं कितवस्य भोगं न प्राप्नोमि। चतुर्थमन्त्रः भवति अन्ये जायां परिमृशन्त्यस्य यस्यागृहद्वेदने वाज्यक्षः पिता माता भ्रातर एनमाहुर् न जानीमो नयता बद्धमेतम्। अस्य अर्थः भवति दूतासक्तस्य जनस्य भार्याम् अन्ये केशाद्य आकर्षणेन अवमानयन्ति। तस्य जनस्य माता पिता भ्राता आत्मीयाः तं जनम् आत्मीयं न मन्यन्ते, अपितु एनं रज्ज्वा बद्ध्वा कारागारं नयत इति अन्येभ्यः निवेदयन्ति। पंचममन्त्रः भवति यदादिध्ये न दविषाण्येभिः परायद्भ्यो वहीये सखिभ्यः न्युक्ताश्च बभ्रवो वाचमक्रत एमि देशां निष्कृतं जारिणीव। अस्य अर्थः यदा अहं चिन्तयामि यत् एभिः अक्षैः दूषितो न भवामि, यदा च बभ्रुवर्णाः अक्षाः कितवैः क्षिप्ताः सन्तः शब्दं कुर्वन्ति तदैव अहं कुलोटा इव क्रीडास्थलं गच्छामि एव। षष्ठमन्त्रः भवति सभामेति कृतवः पृच्छमानो जेष्यामीति तन्वा शुशुजानः अक्षासो अस्य वितरन्ति कामं प्रतिदीव्ने दधत आकृतानि। अस्य अर्थः अहम् एव जयं प्राप्स्यामि इति चिन्तयन् दूतकारः दूतस्थानं प्राप्नोति, किन्तु अक्षः प्रतिपक्षस्य भाग्यम् एव वर्धयति। एतद् दृष्ट्वा द्यूतकारः पराजितः अपि जयिनः द्यूतकारस्य भाग्येन आकृष्टः पुनः द्यूतक्रीडायाम् आकृष्टः भवति। सप्तममन्त्रः अक्षास इदङ्कुशिनो नितो दिनो निकृत्वा नस्तपनास्तापयिष्णवः कुमारदेशना जयतः पुनर्हनो मध्वा सम्पृक्ताः कितवस्य बर्हणा। अस्य अर्थः अक्षाः अंकुशवन्तः भवन्ति, एते कितवं निकृन्तन्ति अर्थात् छेदनं कुर्वन्ति इव। अक्षाः वञ्चनशीलाः अपि भवन्ति। दूतकारस्य धनापहरणेन तत्परिवारस्य पीडामपि जनयन्ति। यथा कश्चन बालः
स्वीयं क्रीडनकम् अपरस्मै दत्वा पुनः स्वीकरोति तथा एव अक्षः दूतकाराय धनं दत्वा मधुसम्पृक्तया वाचा पुनः दूते प्रेरयित्वा तस्मात् सर्वं धनं पुनः प्रतिगृह्णन्ति। अष्टममन्त्रः भवति त्रिपञ्चाशः क्रीडति व्रात येषां देव इव सविता सत्यधर्मा उग्रस्य चिन्मन्यवे नानमन्ते राजा चिदेभ्यो नम इत कृणोति। अर्थः यथा सत्यधर्मा सविता देवः आकाशे परिक्राम्यति तथैव अक्षाणां त्रिपञ्चाशत् संख्याकः संघः आस्फारे विहरति। उग्रस्यापि जनस्य समीपम् अक्षाः न वशीभवन्ति अपितु नृपाः एव अक्षान् नमस्कुर्वन्ति। नवममन्त्रः नीचा वर्तन्त उपरि स्फुरन्त्य हस्तासो हस्तवन्तं सहन्ते दिव्या अंगारा इरिणे न्युक्ताः शीता सन्तो हृदयं निर्दहन्ति। अस्य अर्थः कदाचित् नीचैः वर्तन्ते कदाचित् उपरि स्फुरन्ति। हस्तरहिताः अपि अक्षाः हस्तवन्तं जनम् अभिभवन्ति। दिव्यांगार सदृशाः अर्थात वज्र सदृशाः अक्षाः ईंधनरहिते आस्फारे वर्तमानाः शीताश्च सन्तः अपि कितवस्य हृदयं भस्मीकुर्वन्ति। दशममन्त्रः जाया तप्यते कितवस्य हीना माता पुत्रस्य चरतः क्वस्वित् ऋणावा बिभ्यद्धनमिच्छमानो अन्येषामस्तमुपनक्तमेति। अर्थात क्वचित् विचरतः कितवस्य जाया परित्यक्ता सती संतप्ता, क्वचित् विचरतः पुत्रस्य जननी अपि पुत्रशोकेन संतप्ता। अक्षपराजयेन ऋणवान् कितवः भयकारणात् धनं कामयमानः रात्रौ चौर्यार्थम् उपगच्छति। एकादश मंत्रः स्त्रियं दृष्ट्वाय कितवं तताप अन्येषां जायां सुकृतं च योनिं पूर्वाण्ये अश्वान् युजे हि बभ्रून् सो अग्ने रन्ते वृषलः पपाद। अर्थात अपरेषां सुखिनीं भार्यां सज्जीकृतं गृहं च दृष्ट्वा तथा स्वकीयं दुःखिनीं जायाम् असज्जीकृतं गृहं च स्मृत्वा कितवः संतप्तः। पुनः प्रातःकाले बभ्रुवर्णान् अक्षरूपिणः अश्वान् युनक्ति परन्तु रात्रौ सः कितवः अग्नेः समीपे शीतार्तः सन् सेते। द्वादशमन्त्रस्तावत् यो वः सेनानीर्महतो गणस्य राजा व्रातस्य प्रथमो बभूव तस्मै कृणोमि न धनारुणद्मि दशाहं प्राचीस्तदृतं वदामि। अर्थात हे अक्षाः युष्माकं महतः गणस्य यः नेता आसीत् संघस्य च यः राजा आसीत् तस्मै अक्षाय अहम् अंजलिं करोमि। अहं सत्यं वदामि यत् धने लोभं न करिष्यामि इति। त्रयोदश मंत्रः अक्षैर्मा दिव्यः कृषिमित् कृषस्व वित्ते रमस्व बहुमन्यमानः तत्र गावः कितव तत्र जाया तन्मे विचष्टे सविताय मर्यः। अस्य अर्थः भवति हे कितव अक्षैः मा क्रीड कृषिकार्यम् एव कुरु तेन सम्पादिते धनेन रमस्व तत्र गावः लभ्यन्ते तत्र जाया च लभ्यते एतदेव सविता मह्यम् उक्तवान्। अन्तिम मंत्रः भवति मित्रं कृणुध्वं खलु मृडतानो मानो घोरेण चरताभिधृष्णु निवोनु मन्युर्विशतां मरातिर् अन्यो बभ्रूणां प्रसितौ वस्तु। अर्थात हे अक्षाः यूयम् अस्मासु मैत्रीं कुरुत अस्मान् सुखयत च अस्मान् असह्येन धृष्णुना मा गच्छत किंच युष्माकं क्रोधः अस्माकं शत्रुषु तिष्ठतु अन्यः अर्थात अस्माकं शत्रुः बभ्रुवर्णानां युष्माकम् अक्षाणां बन्धने पतितो भवतु। एवं रूपेण मया अक्षसूक्तस्य सामान्य अर्थः प्रदर्शितः। एतेन वैदिक काले द्यूतक्रीडा प्रचलिता आसीत् इति ज्ञास्यामः। एवं द्वापर युगे अपि द्यूतक्रीडा कौरव पाण्डवानां मध्ये प्रचलिता आसीत् नाम अभवत् तत्तु वयं जानीमः। इदानीन्तन काले अपि द्यूतक्रीडा
बहुत्र प्रचलति। नाम यथा वयं जानीमः रामी क्रीडा इति अस्ति, लटारी क्रीडा इति अस्ति, अत्र तथा ड्रीम् इलेवेन् इति क्रीडा अस्ति। एताः क्रीडाः न केवलं नाम ज्येष्ठाः अस्मत्सदृशाः छात्राः युवकाः अपि क्रीडन्ति। तेषां कृते इदं सूक्तं क्रीडात्यागाय अद्यूतक्रीडात्यागाय उपयोगाय भवति। एवञ्च अधुनापि समाजस्य उन्नत्यै सूक्तमिदम् आवश्यकमस्ति इति उक्त्वा सर्वान् प्रणम्य अत्रैव विरम्यते। धन्यवादाः।